नमोऽस्तेभ्यो विद्यस्तेष्टवो नमो नमः आसीनेभ्यस्तजानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो नमः हर ओं हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिषेभ्यो नमस्काराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः शीत्याय च कूल्याय समर्पयामि पादयो भाग्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे